अम्ब मम विद्यालये प्रवासः अस्ति सार्धैकशतम् रूप्यकाणि एकस्य अहमपि गच्छामि वा अहम् कथम् वदामि पिता खलु धनम् ददाति भवती एव वदतु तातम् कुत्र प्रवासः प्रथमम् विद्यालयतः पक्षिधाम गत्वा वस्तुप्रदर्शनालयम् गच्छन्ति तत्रैव उपाहारम् खादित्वा उद्यानं गच्छन्ति उद्याने क्रीडित्वा गच्छन्त। श्लोकम् उक्त्वा भोजनालयं गच्छन्त। कति गच्छन्ति कति छात्राः भोः मम कक्ष्यायाम् सर्वेऽपि गच्छन्ति ते सर्वे धनमपि दत्तवन्तः इतः परम् अहम् एकाकी ददामि श्वः एव धनं नयतु। अम्बायाः अनुमतिः प्राप्ता अर्धम् कार्यम् समाप्तम् वत्स कस्मिन् विषये अनुमतिः तात मम विद्यालये प्रवासार्थम् पक्षिधाम गच्छन्ति अतः सार्धैकशतं रूप्यकाणि एकस्य सर्वे गच्छन्ति खलु सर्वैः सह मिलित्वा गच्छतु वस्तु प्रदर्शनालयं सम्यक् पश्यतु धन्यवादः तात श्वः धनं नेष्यामि